कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते. Prakriti is said to be the source for the body, the senses, and the doership, and Purusha is said to be the experiencer of pleasure and pain. ಕಾರ್ಯಕಾರಣಗಳುಂಟು ಮಾಡುವುದರಲ್ಲಿ ಪ್ರಕೃತಿಯು ಕಾರಣವೆನಿಸುವುದು. ಸುಖ ದುಃಖಗಳ ಭೋಕ್ತೃತ್ವಕ್ಕೆ ಪುರುಷನು ಕಾರಣವೆನಿಸುವನು. कार्यकारणकर्तृत्वे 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 हेतुः प्रकृतिरुच्यते हेतुः प्रकृतिरुच्यते हेतुः प्रकृतिरुच्यते. कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते. पुरुषः सुखदुःखानां पुरुषः सुखदुःखानां पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते भोक्तृत्वे हेतुरुच्यते भोक्तृत्वे हेतुरुच्यते. पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते. कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तೃತ್ವೇ ಹೇತುರುಚ್ಯತೆ. ಧನ್ಯವಾದ, ನಮಸ್ಕಾರ, ಶುಭವಾಗಲಿ. ದಯವಿಟ್ಟು ತಪ್ಪದೇ ಲೈಕ್ ಮಾಡಿ, ಶೇರ್ ಮಾಡಿ, ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ. ಮತ್ತೊಮ್ಮೆ ಪುನಃ ಧನ್ಯವಾದಗಳು, ನಮಸ್ಕಾರ.